अथ तृतीयोऽध्यायः। श्रीशुक उवाच एवमेतन्निगदितं पृष्टवान् यद्भवान् मम नृणां यन्म्रियमाणानां मनुष्येषु मनीषिणां ब्रह्मवर्चसकामस्तु यजेत ब्रह्मणस्पतिम् इन्द्रमिन्द्रियकामस्तु प्रजाकामः प्रजापतीन् देवीं मायां तु श्रीकामस्तेजस्कामो विभावसुम् वसुकामो वसून् रुद्रान् वीर्यकामोऽथ वीर्यवान् अन्नाद्यकामस्त्वदितिं स्वर्गकामोदितेः सुतान् विश्वान् देवान् राज्यकामः साध्यान् संसाधको विशाम् आयुष्कामोऽश्विनौ देवौ पुष्टिकाम इलां यजेत् प्रतिष्ठाकामः पुरुषो रोदसी लोकमातरौ रूपाभिकामो गन्धर्वान् स्त्रीकामोऽप्सर उर्वशीम् आधिपत्यकामः सर्वेषां यजेत परमेष्ठिनं यज्ञं यजेद्यशस्कामः कोशकामः प्रचेतसं विद्याकामस्तु गिरिशं दाम्पत्यार्थ उमां सतिं धर्मार्थ उत्तमश्लोकं तन्तुं तन्वन् पितॄन् यजेत् रक्षाकामः पुण्यजनानोजस्कामो मरुद्गणान् राज्यकामो मनून् देवान् निर्वृतिं त्वभिचरन् यजेत् कामकामो यजेत् सोममकामः पुरुषं परम् अकामः सर्वकामो वा मोक्षकाम उदारधीः तीव्रेण भक्तियोगेन यजेत पुरुषं परम् एतावानेव यजतामिह निःश्रेयसोदयः भगवत्यचलो भावो यद्भागवतसङ्गतः ज्ञानं यदा प्रतिनिवृत्तगुणोर्मिचक्रमात्मप्रसाद उत यत्र गुणेष्वसङ्गः कैवल्यसम्मतपथस्त्वथ भक्तियोगः को निर्वृतो हरिकथासु रतिं न कुर्यात्। शौनक उवाच इत्यभिव्याहृतं राजा निशम्य भरतर्षभः किमन्यत् पृष्टवान् भूयो वैयासकीं ऋषिं कविम् एतच्छुश्रूषतां विद्वन् सूतनोर्हसि भाषितुम् कथा हरिकथोदर्काः सतां स्युः सदसि ध्रुवम् स वै भागवतो राजा पाण्डवेयो महारथः बालक्रीडनकैः क्रीडन् कृष्णक्रीडां य आददे वैयासकिश्च भगवान् वासुदेवपरायणः उरुगाय गुणोदाराः सतां स्युर्हि समागमे आयुर्हरति वैपुंसामुद्यन्नस्तं च यन्नसौ तस्यर्थे यत्क्षणो नीत उत्तमश्लोकवार्तया तरवः किं न जीवन्ति भस्त्राः किं न श्वसन्त्युत न खादन्ति न मेहन्ति किं ग्रामपशवो परे श्वविड्वराहोष्ट्रखरैः संस्तुतः पुरुषः पशुः न यत्कर्णपथोपेतो जातु नाम गदाग्रजः बिलेबतोरुक्रमविक्रमान् येन शृण्वतः कर्णपुटे नरस्य जिह्वा सती दार्दुरिकेव सूत न चोपगायत्युरुगाय गाथाः भारः परं पट्टकिरीटजुष्टमप्युत्तमाङ्गं न नमेन्मुकुन्दम् शावौ करौ नो कुरुतः सपर्यां हरिर्लसत्काञ्चन कङ्कणौ वा बर्हायिते ते नयने नराणां लिङ्गानि विष्णोर्न निरीक्षतो ये पादौ नृणां तौ द्रुमजन्मभाजौ क्षेत्राणि नानुव्रजतो हरेर्यौ जीवञ्छवो भागवताङ्घ्रिरेणुं न जातुमर्त्योऽभिलभेत यस्तु श्रीविष्णुपद्यामनुजस्तुलस्याश्वसञ्छवो यस्तु न वेदगन्धम् तदश्मसारं हृदयं बतेदं यद्गृह्यमाणैर्हरिनामधेयैः न विक्रियेताथ यदा विकारो नेत्रे जलं गात्ररुहेषु हर्षः अथाभिदेह्यङ्गमनोनुकूलं प्रभाषसे भागवतप्रधानः यदा ह वैयासकिरात्मविद्या विशारदो नृपतिं साधु पृष्टः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे तृतीयोऽध्यायः।